दत्तं सनातनं नित्यं निर्विकल्पं निरामयं हरिं शिवं महादेवं सर्वभूतोपकारकं सर्वभूतोपकारकम् नारायणं महाविष्णुं स्वर्गस्थित्यन्तकारणं निराकारञ्च सर्वेशं कार्तवीर्यवरप्रदम् अत्रिपुत्रं महातेजं मुनिवन्द्यं जनार्दनं द्राबीजं वरदं शुद्धं ह्रीं बीजेन समन्वितम् त्रिगुणं त्रिगुणातीतं त्रियामावति రామం రమాపతిం కృష్ణం గోవిందం పీతవాసనం దిగంబరం నాగహార వ్యాఘ్రచర్మోత్తరీయ భస్మగంధాదిప్త మాయాముక్తం జగత్పతి निर्गुणं च गुणोपेतं विश्वव्यापिनमीश्वरं ज्ञात्वा देवं महात्मानं विश्ववन्द्यं प्रभुं गुरुं किरीटकुण्डलाभ्यां च युक्तं राजीवलोचनं चन्द्रानुजं चन्द्रवक्तं रुद्रं इन्द्रादिवन्दितम् नारायणा ना विरूपाक्षा दत्तात्रेय नमोऽस्तु ते अनन्त कमलाकान्ता औदम्बरस्थितप्रभो निरञ्जनामहायोगीन् दत्तात्रेय नमोस्तु ते महाबाहो मुनिमणे सर्वविद्याविशारदा सावरं जंगमात्मानं दत्तात्रेय नमोस्तुते ऐद्यां पातु महावीर्यो वाह्यां प्रणव पूर्वकं यम्याम भक्तत्रिजो रक्षे निवृत्त्यां भक्तवत्सलः प्रातिच्चाम् पातु योगीसो योगिनां हृदये स्थितः अनिल्यां वरद शंभो कौबेर्यां जगत प्रभु ऐशान्यां पातु मे रामो गुर्वं पातु महामुनि षडक्षरो महामंत्र पात्वदस्ता जगत्पिता ऐश्वर्य पंक्ति दो रक्षे यदुराज वरप्रदः अकारादीक्षकारातः सदा रक्षेत् विभुः स्वयम् अधिनादस्य दत्तस्य हृदयं सर्वकामदम् दत्तं दत्तं पुनर्दत्तं योगयो वदे भक्तिसंयुतः तस्य पापानि सर्वाणि क्षयं यान्ति न संशयः यदि तं पठिते नित्यं हृदयं सर्वकाम विशाच साकिनी भूता डाकिनी काकिनी तदा ब्रह्म राक्षस वेताळा क्षोटिङ्ग गच्छन्ति पदन देव नात्र कार्य विचारणा ग प्रद साक्षात्नोरद प्रपूरक पटे नर जन्म मृत्यु तीर्थ्वा सुखं प्राप्त भक्तिमा जन्म मृत्यु तुवा सुखं प्राप्नोति भक्तिमा दत्त सनातन नि विकल्पं निरामयम्